ज्योतिर्वयं नमो ब्रह्ममय देवतां स्वाहा इदं सर्वमानन्दायिदं दीपं रामं ओम आवाहन आवाहन संस्थापन सन्निधान सकल उंटन उंटन धनम क्रम समुद्राप सहिते ओम नवीन कल्याण स्वाहा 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 संसार संसत्ताय दंदम दंदो कल्याण स्वाहा ओम बनाय स्वाहा बनाय स्वाहा बनाय स्वाहा समानाय स्वाहा मतवचन विशेष स्वाहा ग्रासं चत्वा उन्नाचनाय स्वाहा ओम प्राचन दंदो कल्याण स्वाहा इदं सा पंचम सत्ताय नमो नमः। বাঁ হাতটা লগাইব, বাঁ হাতটা লগাব, মুখটো বুলিব, সেই কান পাখରେ କୁହ, କାନ ପାଖରେ ଓಂ ତ୍ର୍ୟମ୍ବକଂ ଯଜାମହେ ସୁଗନ୍ଧିଂ ପୁଷ୍ଟିବର୍ଦ୍ଧନଂ ଉର୍ବାରୁକମିବ ବନ୍ଧନାନ୍ ମୃତ୍ୟୁମୁଖୀୟ ମାମୃତାତ୍। ଓಂ ତ୍ର୍ୟମ୍ବକଂ ଯଜାମହେ ସୁଗନ୍ଧିଂ ପୁଷ୍ଟିବର୍ଦ୍ଧନଂ ଉର୍ବାରୁକମିବ ବନ୍ଧନାନ୍ ମୃତ୍ୟୁମୁଖୀୟ ମାମୃତାତ୍। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् उर्वारुकमिव बन्धनान् मृत्यो मुखीय मामृता। ଡାହାଣ ହାତ ଏଠି ଲଗो, ବାଁ ହାତ ଛାଡ଼, କାନ ଲଗो। ଓಂ ତୀକ୍ଷ୍ଣ ଶୃଙ୍ଗାୟ ବିଦ୍ମହେ ପାଦ ଚତ୍ୱାର ଧୀମହି ତନ୍ନ ବୃଷ ପ୍ରଚୋଦୟାତ୍। ଓಂ ତୀକ୍ଷ୍ଣ ଶୃଙ୍ଗାୟ ବିଦ୍ମହେ ପାଦ ଚତ୍ୱାର ଧୀମହି ତନ୍ନ ବୃଷ ପ୍ରଚୋଦୟାତ୍। ଓಂ ତୀକ୍ଷ୍ଣ ଶୃଙ୍ଗାୟ ବିଦ୍ମହେ ପାଦ ଚତ୍ୱାର ଧୀମହି ତନ୍ନ ବୃଷ ପ୍ରଚୋଦୟାତ୍। ହଁ, ଧର ତ ଦିଆ, ସେ ଫୁଲକୁ ଧର, ଫୁଲକୁ ଧର।